श्रीः श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीरङ्गरामानुजमहादेशिकाय नमः। श्रीदेवी महात्म्यं दुर्गासप्तशती। अयि जगदम्ब मदम्ब कदम्बव न प्रियवासिनि हासरते शिखरि शिरोमणि दुङ्ग हिमालय शृङ्गनिजालय मध्यगते मधुमधुरे मधुकैडपगञ्जिनि कैडपभञ्जिनि रासरते जय जय हे महिषासुर मर्दिनि रम्यकपर्दिनि शैलसुते। जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते। महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः। विनियोगः। अस्य श्रीमद्यचरित्रस्य विष्णुर्ऋषिः श्रीमहालक्ष्मीर्देवता उष्णिक्छन्दः शाकम्भरीशक्तिः दुर्गाबीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहालक्ष्मीप्रीत्यर्थे मध्यमचरित्रजपे विनियोगः। 33rd श्लोका। अमायदादिमहदा प्रतिशब्दो महानभूत् सुक्षुभु सकलालोका समुद्रा च गम्भीरे सचालवसुधाशीलो सकला च महीधराः जयेति देवा च मुदा तामुषु सिंहवाहिनीं दुष्टुर्मुनयच्चैनां भक्तिरम्नात्ममूर्तये दृष्ट्वा समस्तं संक्षुप्तं त्रैलोक्य ममरारय सन्नद्धा सैन्यास्ते समुद्रस्तुरुदायुताः आकिमेतदिति क्रोधाता भाष्यमहिषासुरः अप्यदावदतं शब्दमशेषैरसुरैर्वृतः सददर्श ततो देवीं व्याप्तलोकत्रयां द्विषा पादाक्रान्त्यानदभुवं क्रीडोल्लिखिताम्बरां क्षोभिदाशेषपातालां धनुर्जानिस्वनेन ताम् तिसो भुजसहस्रेण समन्दाद्व्याप्य संस्थितां ततः प्रवृते युद्धं दयादेव्या सुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादिपितदिगन्धरं महिषासुर सेनानिशिक्षुराख्यो महासुरः युयुते सामरश्चान्ये चतुरङ्गफलान्वितः रथानामयुधैषट् विरुधक्राख्यो महासुरः आयुध्यदायुधानां च सहस्रेण महाहनुः 50 पिश्चनियुधैर
शिलो महासुरः अयुतानां सदैषट् विर्बाष्कलो युयुतेरणे गजवाजिसहस्रौघैरनेकैः परिवारितः वृतोरदानां गोट्या च युत्ते तस्मिन् युध्यत पिडालाख्यो युतानां च पञ्चाशत्भिरदायुधैः युयुते संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुधसो रदनागहयैर्वृता